ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवम् उपास्महे ऋग्यजुसामरूपाय वेदाहरणकर्मणे प्रणबोधपीठवचसे महाश्वशिरसे नमः। श्रीमते वेदपुरुषाय नमः। श्रीपुराणपुरुषोत्तमाय नमः। श्रीमद्भागवते प्रथमस्कन्धे अथ एकादशसूतौ सूतौवाच आनर्तान् स उपव्रज्य सुहृदान् जनपदान् स्वकान् दद्मौ दर्परं तेषां विषादं शमयन्निव स उच्चकाशे धवलोदरोदरोऽप्यरुक्रमस्यादरषोडशोणिमा दाद्मायमानः करकञ्जसम्पुटे यथाब्जखण्डे कलहं स उत्स्वनः तामुपसृत्य निनदं जगद्भयभयावहं प्रत्युद्ययुः प्रजाः सर्वा भर्तृदर्शनलालसाः तत्रोपनीतबलियोरवेर्दीपमिवादृताः आत्मा रामं पूर्णकामं निजलाभेन नित्यदा प्रीत्युत्फुल्लमुखाः प्रोचुर्हर्षगद्गदया गिरा पितरं सर्वसुहृदमवितारमिवार्भकाः नतास्मते नाथ सदाङ्घ्रिपङ्कजं विरिञ्च वैरिञ्च सुरेन्द्रवन्दितं परायणं क्षेममिहेच्छतां परं न यत्र कालः प्रभवेत् परः प्रभुः भवायनस्त्वं भव विश्वभावन त्वमेव माता सुहृत्पतिः पिता तं सद्गुरुर्नः परमं च दैवतं यस्यानुवृत्त्या कृतिनो बभूविम अहो सनाथा भवता स्म यद्वयं त्रैविष्टपानामपि दूरदर्शनं प्रेमस्मितस्निग्धनिरीक्षणाननं पश्येम रूपं तव सर्वसौभगं यर्हम्बुजाक्षापससार भो भवान् कुरुन् मधुन्वाथ सुहृद्दिदृक्षया तत्राब्धकोटिप्रतिमः क्षणो भवेद्रविम्बिनाक्ष्ण्योरिव नस्तवाच्युत इति चोदीरितः वचः प्रजानां भक्तवत्सलः शृण्वानुनुग्रहं दृष्ट्या वितन्वन् प्राविशत्पुरीं मधुभोजदसारहारः कुकुरान्धकवृष्णिभिः आत्मतुल्यबलैर्गुप्तां नागैर्भोगवतीमिव सर्वतोरुसर्वविभव पुण्यवृक्षलताश्रमैः उद्यानोपवनारामैर्वृत्तपद्माकरश्रियं गोपुरद्वारमार्गेषु कृतकौतुकतोरणां चित्रध्वजपताकाग्रैरन्तः प्रतिहतातपां सम्मार्जितमहामार्गरथ्यापणकचत्वरां सिक्तां गन्धजलैरुक्तां फलपुष्पाक्षताङ्कुरैः द्वारि द्वारि गृहाणां च दध्यक्षतफलेक्षुभिः निशम्यं क्षुभिः अलङ्कृतां पूर्णकुम्भैर्बलिभिर्धूपदीपकैः निशम्य पृष्ठमायान्तं वसुदेवो महामनाः अक्रूरश्चोग्रसेनश्च रामश्चाद्भुतविक्रमः प्रद्युम्नश्चारुदेष्णश्च शाम्भो जाम्बवती सुतः प्रहर्षवेगोच्छ्वसितशयनासनभोजनाः वारणेन्द्रं पुरस्कृत्य ब्राह्मणैः ससुमङ्गलैः शङ्खतुर्यनिनादेन ब्रह्मघोषेण चाधृताः प्रत्युजग्मुरथिर्हृष्टाः प्रणयागतसाध्वसाः वारमुख्याश्च शतशो यानैस्तदर्शनोत्सुकाः लसत्कुण्डलनिर्भातकपोलवदनश्रियाः नटनर्तकगन्धर्वाः श्रीसुतमागतबन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनाम्। वारमुख्याश्च शतशो यानैस्तदर्शनोत्सुका
असत्कुण्डलनिर्वातकपोलबदनश्रियाः नटनर्तकगन्धर्वाः सूतमागधबन्दिनः गायन्ति चोत्तमश्लोकचरितान्यद्भुतानि च भगवांस्तत्र बन्धूनां पौराणामनुवर्तिनां यथा विद्युपसंगम्य सर्वेषां मानमाददे प्रह्वाभिवादनाश्लेषकरस्पर्शस्मिते क्षणैः आश्वास्य चाश्वपाकेभ्यो वरैश्चाभिमतैर्विभुः स्वयं च गुरुभिर्विप्रैः सदारैः स्थविरैरपि आशीभिर्युज्यमानुन्नैर्बन्दिभिश्चाभिसत्पुरं राजमार्गं गते कृष्णे द्वारकायाः कुलस्त्रियः अर्मण्यरुहुर्विप्रतदीक्षणमहोत्सवाः नित्यं निरीक्षमाणानां यदपि द्वारकौकसां नैव तृप्यन्ति हि दृशः श्रियो धामाङ्गमच्युतं श्रियो निवासो यस्योरः पानपात्रं मुखं दृशां बाहवो लोकपालानां सारङ्गाणां पदाम्बुजं सीतातपत्रव्यजनैरुपस्कृतः प्रसूनवर्षैरभिवर्षितः पथि पिशङ्गवासा वनमालया बभौ घनो यथार्कोडुपचापवैद्युतैः प्रविष्टस्तुं गृहं पित्रोः परिषक्तः स्वमातृभिः ववन्दे शिरसा सप्त देवकी प्रमुखा मुदा ताः पुत्रमङ्कमारोप्य स्नेहस्नुतपयोधराः हर्षव्यूहलितात्मानः शिशिचुर्नेत्रजैर्जलैः अथाभिषत्स्वभवनं सार्वकाममनुत्तमं प्रासाद यत्र पत्नीनां सहस्राणि च षोडश पत्न्यः पतिं प्रोष्य गृहानुपागतं विलुक्य सञ्जातमनो महोत्सवाः उतस्तुरारात् सहसासनाशयात् साकं व्रतिर्व्रीडितलोचनाननाः तमात्मजैर्दृष्टिभिरन्तरात्मना दुरन्तभावाः परिरेभिरे पथिं निरुद्धमप्यस्त्रबदम्बुनेत्रयोर्विलज्जतीनं भृगुवरीयवैक्लवात् यद्यप्यसौ पार्श्वगतो रहो गतस्तथापि तस्याङ्घ्रियुगं नवं नवं पदे पदे का विरमेत तत्पदाच्चलापि यच्छिर्न जहाति कर्हिचित् एवं नृपाणां क्षितिभारजन्मना मोक्षौहिणीभिः परिवृत्ततेजसां विधाय वैरं श्वसनो यथा नलं मिथो बधेनो परतो निरावयुधाः स एष नरलोकेऽस्मिन्नवतीर्णः स्वगं स्वमायया रेमे स्त्रीरत्नकूटस्थो भगवान् प्राकृतो यथा उद्दामभावपिशुनामलबलगुहास व्रीडावलोकनिहतो मदनोऽपि यासाम् सम्मुह्य चापमजहात प्रमदोत्तमास्ता यस्येन्द्रियं विमथितुं कुहकैर्न शेकुः तमयं मन्यते लोको ह्यसङ्गमपि सङ्गिनम् आत्मौपम्येन मनुजं वाप्रीन्वान्यतो बुधः एतदीशनमीशस्य प्रकृतिस्थोऽपि तद्गुणैः न युज्यते सदात्मस्थैर्यथा बुद्धिस्तदाश्रया तं मे निरेबलामूढास्त्रैणं चानुव्रतं रः अप्रमाणविदो भर्तुरीश्वरं मतयो यथा जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषीयोपाख्याने श्रीकृष्णद्वारकाप्रवेशो नामैकादशहरये नमः। अथ द्वादश शौनक उवाच अश्वत्थाम्नोपसृष्टेन ब्रह्मशीर्ष्णुरुतेजसा उत्तराया हतो गर्भ ईशेनाजीवितः पुनः तस्य जन्म महाबुद्धेः कर्माणि च महात्मनः निधनं च यथैवासीत् सप्रीत्य गतवान् यथा तदिदं श्रोतुमिच्छामो गदितुं यदि मन्यसे ब्रूहि नः श्रद्धानानां यस्य ज्ञानमदात्सुकः सूत उवाच
अपि पलद्धर्मराजः पितृभद्रान् रञ्जयन् प्रजाः निःस्पृहः सर्वकामेभ्यः कृष्णपादाब्जसेवया सम्पदः कतवो लोका महिषी भ्रातरो मयि जम्बूद्वीपाधिपत्यं च यशश्च त्रिदिवं गतम् किं ते कामः सुरस्पार्हा मुकुन्द मनसो द्विजाः अधिजह्नुर्मुदं राज्ञः क्षुधितस्य यथेतरे मातुर्गर्भगतो वीरः स तदा भृगुनन्दन ददर्श पुरुषं कञ्चिदह्यमानोऽस्त्रतेजसा अङ्गुष्ठमात्रममलं स्फुरत्पुरटमौलिनम् अपि च दर्शनं श्यामं तडिद्भासां समुच्युतं श्रीमद्दीर्घचतुर्बाहुं तप्तकाञ्चनकुण्डलं क्षतजाक्षं गदापाणिमात्मनः सर्वतो दिशं परिभ्रमन्तमुल्काभां भ्रामयन्तं गदां मुहुः अस्त्रतेजः स्वगदया निहारामिव गोपतिः विधमन्तं सन्निकर्षे पर्येक्षत क इत्यसौ विधूय तदमेयात्मा भगवान् धर्मगुब्धिवोः मिषतो दशमासस्य तत्रैवान्तर्दधे हरिः ततः सर्वगुणोदर्के सानुकूलग्रहोदये यज्ञे वंशधरः पाण्डोर्भूयः पाण्डुरिवौजसा तस्य प्रीतमना राजा विप्रैर्धौम्यकृपादिभिः जातकं कारयामास वाचयित्वा च मङ्गलं हिरण्यं गां ग्रामान् हस्त्यस्वान्नृपतिर्वरान् प्रादात् स्वन्नं च विप्रेभ्यः प्रजातीर्थे सतीर्थवेत् तमूचुर्ब्राह्मणास्तुष्टा राजानां प्रश्रयान्वितम् एष ह्यस्मिन् प्रजातन्तौ पुरूणां पौरवर्षभः दैवेन प्रतिघातेन शुक्ले संस्थामुपेयुषि रातो वोऽनुग्रहार्थाय विष्णुना प्रभविष्णुना तस्मान्नाम्ना विष्णुरात इति लोके बृहत्स्रवाः भविष्यति न सन्देहो महाभागवतो महान् युधिष्ठिर उवाच अप्येष वंश्यान् राजर्षीन् पुण्यश्लोकान् महात्मनः अनुवर्तेतस्विद्यशसा साधुवादेन सत्तमाः ब्राह्मणा ऊचुः पार्थ प्रजापिता साक्षाद्दिक्ष्वाकुरिव मानवः ब्रह्मण्य सत्यसन्धश्च रामो दाशरथिर्यथा एष दाता शरण्यश्च यथा ह्यौषि नरः शिभिः यशोभितनिता स्वानां दौष्यन्तीरिव यज्जनाम् धन्विनामग्रणीरेष तुल्यश्चार्जुनयोर्द्वयोः हुताश इव दुर्धर्षः समुद्र इव दुस्तरः मृगेन्द्र इव विक्रान्तो निषेव्यो हिमवानिव तितिक्षुर्वसुधेवासो सहिष्णुः पितराविव पितामह समः साम्ये प्रसादे गिरिशोपमः आश्रय सर्वभूतानां यथा देवो रमाश्रयः सर्वसद्गुणमाहात्म्ये एष कृष्णमनुव्रतः रन्ति देवैवोदारो ययातिरिव धार्मिकः धृत्या बलिसमः कृष्णे प्रह्लाद इव सद्ग्रह आहतर्तेषु स्वमेधानां वृद्धानां पर्युपासकः राजर्षीणां जनयिता शास्ताचोत्पथगामिनां निगृहीता कलेरेश भुवो धर्मस्य कारणात् तक्षकादात्मनो मृत्युं द्विजपुत्रोपसर्जितात् प्रपच्यतोपसृत्य मुक्तसङ्गः पदं हरेः जिज्ञासितात्मयाथात्म्यो मुनिर्व्याससुतादशौ हित्वेतं नृपगङ्गायां यस्यत्यद्धा कृतो भयम् इति राज्ञा उपादिश्य विप्राजातककोविदाः लब्धा पचितयः सर्वे प्रतिजग्मुः स्वकान् गृहान् स एष लोके विख्यातः परीक्षिदिति यत्प्रभुः गर्भे दृष्टमनुध्यायन् परीक्षेत नरेष्वया
स राजपुत्रो बभृदे आशु शुक्लैवोडुपः आपूर्यमाणः पितृभिः काष्ठाभिरीवशोऽन्वहम् यक्ष्यमाणोऽश्वमेधेन ज्ञातिद्रोहजिहास्यया राजा लब्धधनो दद्या वन्यत्र करदण्डयोः तदभिप्रेत तदभिप्रेतमालक्ष्य भ्रातरोच्युतचोदिताः धनं प्रहीणमाजह्रुरुदिच्यं दिशि भूरिशः तेन सम्भृतसंभारो धर्मपुत्रो युधिष्ठिरः बाजिमेधैस्त्रिभिर्भीतो यज्ञैः समयजद्धरिम् आहूतो भगवान् राज्ञा याजयित्वा द्विजैर्नृपम् उवास कतिचिन्मासान् सुहृदां प्रियकाम्यया ततो राज्ञाभ्यनुज्ञातः कृष्णया सह बन्धुभिः ययौ द्वारवतीं ब्रह्मन् सार्जुनो यदुभिवृतः ततो राज्ञाभ्यनुज्ञातः कृष्णया सह बन्धुभिः ययौ द्वारवतीं ब्रह्मन् सार्जुनो यदुभिवृतः भिर्वृतः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने परीक्षितजन्माद्युत्कर्षो नाम द्वादशहरे नमः। श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेवम् अनंत वैकुंठ मुकुंद कृष्ण।